इयं आकाशवाणी संप्रति वार्ताः श्रूयन्ताम् प्रवाचकः गणेशः हेगडे आदौ मुख्य वार्ताः राष्ट्रव्यापी सूच्यौषधाभियानन्तर्गतम् निःशुल्क कोविड रोधी सावधानिक सूच्यौषधस्य विशेषाभियानम् अद्य समारब्धम् अस्ति। वर्षाकालीन संसत् सत्रारम्भात् पूर्वं श्वः सर्वदलीय संगोष्ठी आहूता अस्ति। प्रधानमंत्री श्री नरेन्द्र मोदी श्वः उत्तर प्रदेशस्य कैथेरी ग्रामे बुंदेलखंड द्रुतमार्ग राजमार्गस्य उद्घाटनं करिष्यति। भारतीय प्रौद्योगिकी संस्थान मद्रास इति भारतस्य सर्वश्रेष्ठं शैक्षणिक संस्थानम् अस्ति। स्नातकस्तरीय सामान्य विश्वविद्यालय प्रवेश परीक्षा 20-22 इत्यस्य प्रथमं चरणं अद्य आरभ्य प्रारब्धम्। श्रीलंकायां प्रधानमंत्री रानिल विक्रमसिंघे कार्यवाहक राष्ट्रपति रूपेण शपथग्रहणं कृतवान्। अपि च ब्रिटेन देशे द्वितीय स्तरीय मतदाने बोरिस जॉनसन इत्यमुं कंजर्वेटिव पार्टीति दलस्य नेतृरूपेण प्रधानमंत्री रूपेण च विजेतुं ऋषि सुनकः अत्यधिकमतान् प्राप्तवान्। प्रियाः श्रोतारः, देशे कोविड महामारी संकटं इदानीमपि पूर्णतो न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधं अवश्यमेव स्वीकुर्वन्तु, अनवधानतां नैव आचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु, मुखनासिकावरकं धारयन्तु, दैहिकदूरतां पालयन्तु, पाणिपादञ्च यथासमयं प्रक्षालयन्तु। अथ वार्ताः विस्तरेण। स्वास्थ्यमन्त्रिणा डॉक्टर मनसुख मांडविया वर्येण उक्तं यत् आगामिषु 75 दिवसेषु सर्वेषां प्रौढानां कृते निःशुल्कं कोविड रोधी सूच्यौषधस्य सावधानिक मात्राभियानम् आरब्धम् अस्ति। अस्य प्रभाविपरक सूच्यौषधस्य विशेषाभियानस्य उद्देश्यम् 18 वयस्कानां ततोऽपि अधिक वयस्कानां योग्यानां च मध्ये अस्य सूच्यौषधस्य उपभोगवर्धनं वर्तते इति। मांडवीयावर्येण ट्वीट माध्यमेन पात्रेभ्यः सर्वेभ्यः प्रभाविपरकं सावधानिकं सूच्यौषधं प्राप्तुं आग्रहः कृतः। सः उक्तवान् यत् प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे सर्वकारः स्वास्थ्य सुरक्षित भारतस्य निर्माणे प्रतिबद्धः अस्ति। इदम् अभियानं स्वतन्त्रतायाः अमृतमहोत्सवस्य भागरूपेणापि प्रचाल्यते। लोकसभाध्यक्षः श्री ओम बिरला वर्यः सोमवासरे प्रारभ्यमाणस्य वर्षाकालीन सत्रस्य पूर्वं श्वः सर्वदलीय संगोष्ठीम् आहूतवान् अस्ति। बिरला वर्यः सदनस्य सुचारु संचालनार्थं राजनैतिक दलानां समर्थनं याचयिष्यति। राज्यसभाध्यक्षः एम वेंकैया नायडूः अपि अस्य मासस्य 17 दिनांके उच्चसदनस्य विभिन्न दलानां तलनेतॄणां सभाम् आहूतवान्। सर्वेषां राजनैतिक दलानां सहकार याचनार्थं सर्वकारेण सर्वपक्षीय समागमः अपि तस्मिन्नेव दिने आहूतः अस्ति। वर्षाकालीन अधिवेशनम् अगस्त मासस्य 12 दिनांकपर्यन्तं भविष्यति। अस्मिन् काले राष्ट्रपति उपराष्ट्रपति निर्वाचनञ्च भविष्यति इत्यनेन कारणेन सत्रं बहु महत्वपूर्णम् अस्ति। सोमवासरे राष्ट्रपति निर्वाचनं भविष्यति, अथ अगस्त मासस्य 6 दिनांके उपराष्ट्रपति निर्वाचनं भविष्यति। प्रधानमंत्री श्री नरेन्द्र मोदी श्वः उत्तर प्रदेशस्य कैथेरी ग्रामे बुंदेलखंड द्रुतमार्गस्य उद्घाटनं करिष्यति। प्रधानमंत्री श्री नरेन्द्र मोदी श्वः उत्तर प्रदेशं गमिष्यति, तत्र जलौन मण्डलस्य कैथेरी ग्रामे बुंदेलखंड द्रुतमार्गस्य उद्घाटनं च करिष्यति। आकाशवाण्याः संवाददातृम् अनुसारेण प्रधानमंत्री श्री नरेन्द्र मोदी 20-उत्तर 2000 तमाब्दे
फरवरी मासस्य एकोनत्रिंशत् दिनांके बुंदेलखंड द्रुतमार्गस्य आधारशिलां स्थापितवान् आसीत्। षण्णवत्युत्तर द्विशत किलोमीटरात्मकस्य अस्य चतुष्पथमार्गस्य निर्माणं पञ्चाशदुत्तर अष्टशताधिक चतुर्दश सहस्रकोटि रूप्यकाणां विनिवेशेन कृतं वर्तते। मार्गमिदं षट्पथरूपेणापि प्रवर्तयितुं शक्यते। एतद् द्रुतगराजमार्गं चित्रकूटमण्डलस्य गोण्डा ग्रामस्य पञ्चत्रिंशत्तम राष्ट्रिय राजमार्गाद् आरभ्य इटावा मण्डलस्य कुदरैल मार्ग ग्राम पर्यन्तं विस्तरितं वर्तते। एतत् द्रुतराजमार्गं चित्रकूट बांदा महोबा हमीरपुर जलौन औरैया इटावा मण्डलान् संपर्कं करोति। संस्कृतवार्तायाः संस्करणमिदं इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अपि च न्यूज़ ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। अद्य नवदिल्ल्यां शिक्षामन्त्रिणा श्री धर्मेन्द्र प्रधानेन शैक्षणिक संस्थानानां प्रचलित वर्षस्य अंकतालिका प्रवाचिता। एतदनुसारेण बेंगलुरुस्थं भारतीय विज्ञान संस्थानं विज्ञान संस्थानेषु उत्तमतम संस्थानम् अस्ति। अहमदाबादस्थं भारतीय प्रबंधन संस्थानं प्रबंधन संस्थानेषु प्रथमम् अस्ति। मद्रासस्थ भारतीय प्रौद्योगिकी संस्थानं अभियांत्रिकी संस्थानेषु सर्वश्रेष्ठम् अस्ति। मिरांडा हाउस दिल्ली सर्वोत्तमः महाविद्यालयः अस्ति। जामिया हमदर्द दिल्ली देशस्य सर्वश्रेष्ठम् औषधि विज्ञान संस्थानम् अस्ति। अस्मिन् अवसरे श्री धर्मेन्द्र प्रधानेन उक्तं यत् एकविंशति शताब्दिः ज्ञानस्य नवीनतायाः शताब्दिः च भविष्यति इति। स्नातकस्तरीय सामान्य विश्वविद्यालय प्रवेश परीक्षायाः प्रथमं चरणं अद्य आरभ्यते। अद्य देशस्य पञ्चशत नगरेषु तथा देशात् बहिः दश नगरेषु च एषा परीक्षा प्रारभ्यते। प्रथम चरणान्तर्गतं जुलै मासस्य पञ्चदश षोडश नवदश विंशति दिनांकेषु परीक्षा आयोज्यमाना वर्तते। राष्ट्रिय परीक्षा प्राधिकरणं एतद्विषये उक्तं यत् सर्वे केन्द्राः सीसीटीवी इत्यस्य अवगमने अस्ति अथ निष्पक्षरूपेण परीक्षाचालनार्थं तरंगप्रतिरोधकयुक्ताः च सन्तीति। उक्तञ्च सर्वेभ्यः परीक्षार्थिभ्यः नूतन मुखनासिकावरकं प्रदास्यते। प्रथमचरणे तावत् दशसहस्रोत्तर अष्टलक्ष परीक्षार्थिनां कृते अवसरः प्रदत्तः। अग्रिममासे चतुर्थादारभ्य दशमदिनांकपर्यन्तम् आयोजयिष्यमाणे द्वितीयचरणे अशीतिसहस्रोत्तर षट्लक्ष परीक्षार्थिनः परीक्षां लिखिष्यन्ति। श्रीलंकायां प्रधानमन्त्री रानिल विक्रमसिंघे राष्ट्रपति गोतबाया राजपक्षस्य पदत्यागानन्तरं कार्यवाहक राष्ट्रपतिरूपेण शपथम् गृहीतवान्। ब्रिटेन देशे ऋषि सुनकः पूर्व ब्रिटिश वित्तमंत्री अस्ति आसीत्। सः द्वितीय स्तरीय मतदाने बोरिस जॉनसन इत्यमुं कंजर्वेटिव पार्टीति दलस्य नेतृ रूपेण प्रधानमंत्री रूपेण च विजेतुं अत्यधिक मतान् प्राप्तवान्। माध्यमानुसारेण सनकः एकोत्तर एकशत मतैः शीर्षस्थाने अस्ति। मुख्यवार्ताः पुनरेकवारम्। राष्ट्रव्यापी सूच्यौषधाभियानान्तर्गतं निःशुल्क कोविड रोधी सावधानिक सूच्यौषधस्य विशेषाभियानम् अद्य समारब्धम् अस्ति। वर्षाकालीन संसत् सत्रारम्भात् पूर्वं श्वः सर्वदलीय संगोष्ठी आहूता अस्ति। प्रधानमन्त्री श्री नरेन्द्र मोदी श्वः उत्तरप्रदेशस्य कैथेरी ग्रामे बुंदेलखंडस्य द्रुतराज्यमार्गस्य उद्घाटनं करिष्यति।
भारतीय प्रौद्योगिकी संस्थान मद्रास इति भारतस्य सर्वश्रेष्ठं शैक्षणिक